सर्वेभ्यः नमो नमः। एतत् पश्यन्तुं सर्वेषां मम हार्दिक अभिनन्दनानि। अन्य एक संस्कृतनाटकेन आगच्छामः। सद्यः करोना विषाणुना जनानां जीवनशैल्यां परिवर्तनं जातं, परन्तु अस्माकं पुराणानां पूर्वजनानां च अनुसारं शरणागतिमार्गः प्रायः सर्वेषां जीवनशैलीं परिवर्तयति। तर्हि द्वौ समानौ वा, अथवा तयोः किमपि सम्बन्धौ स्तः वा? वयम् अस्माकं कल्पनाशक्तिं प्रेरितवन्तः। तस्य फलमिदं नाटकम्। अन्ते यथा इच्छसि तथा समापनं कुर्याः। नाटकं सिंहपुरस्य संस्कृतप्रेमिभिः लिखितं, निर्देशितम्, अभिनयं च भवति। इदानीं नाटकं रोचन्ताम्। धन्यवादाः। शास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णोः पदमवाप्नोति भयाशोकादिवर्जितः। निरञ्जन, अद्य सर्वे 2 घण्टाभ्यां गृहशुद्धिकार्यं करणीयम्। पुत्री निर्मला, अहमपि वा? अहं वृद्धः, अतः मह्यं सुलभकार्यं यच्छतु। न तातः, गत 2 दिनौ भवन्तम् ईषज्वरम् आसीत्। श्वः कोविड् परीक्षामपि भवति। आवां चिन्तितः भवावः, अतः भवान् विश्रामं करोतु। आवां व्यवहरिष्यावः। हे माधव, मम कोविड् परीक्षाम् अनियतं भवेत्। अहं शयनगृहे आश्रये। आधिकगर्भत्वकाले त्वामपि न गालयसि। क्षेमेण कार्यं कुर्वतु। अस्तु तातः, धन्यवादः। चिन्ता मास्तु। निर्मला प्रिये, परन्तु इदानीं सोमवारस्य प्रातः कालम्। कार्यालयकार्यं भवेम प्रिये। अस्तु, परन्तु गतमासात् तालनम्नं स्थापने अस्ति। कार्यं गृहातेव निरञ्जन। सर्वे गृहे तिष्ठन्ति, अतः गृहमार्जनकार्यान् वर्धितवन्तः। कर्मकरी अपि आगन्तुं न शक्यताम्। अहम् एकाकिनी कथं सर्वाणि कार्याणि कुर्वाणि? कृपया चेततु निरञ्जन। छः, एतत् करोना अतिक्लेशकः भवति। कार्यालयगृहाभ्यां कार्यैः मया विश्रामं न भवेय। परन्तु कोऽपि विकल्पं नास्ति। निरञ्जन, स्नानशालां शुद्धयति वा अथवा वस्त्राणि प्रक्षालयति वा? तव चित्तं निरञ्जन। तत्समये अहं पाकं समापयामि। अस्तु, अहं स्नानशालां शुद्धयामि। तदनन्तरं संयुक्तसेवामध्ये कार्यमेलनाय वनिष्यामि। हे भगवन्, ताळनम्नं शीघ्रमेव समाप्तं भवेत्। एतत् निरञ्जनपरिवारस्य 20 वर्षस्य ताळनम्नसमये दिनस्य नियतकार्यक्रमम् अभवत्। अग्रिमदिने
निरञ्जनस्य गृहे। इदानीं मम श्वश्रूं कथमस्ति? तस्य कोविड परीक्षां नियतमस्ति। अति क्षीणं भवति। औषधं दत्तवान्। अहं चिकित्सालये तस्य प्रवेशाय आयोजामि। रोगनिरोधनेन सिद्धिं कर्तुं शक्यते वा महोदय? अधुना न। प्रथमे तस्य ज्वरं साम्यं भवेत्। विश्रामम् अद्य तस्य बहु आवश्यकमस्ति। चिन्ता मास्तु, सः शीघ्रमेव कुशलं भवेत्। आम्, रोगी अस्ति खलु? रोगी, आम्, तस्य कृते अस्तु, सम्यक्। अस्तु, करोना केर् चिकित्सालये आयोजितवान्। रुग्णवाहनम् अर्धघण्टायां तं स्वीकर्तुम् आगमिष्यति। परः भवद्भ्यां वदिष्यामि। अस्तु महोदय, धन्यवादः। अहमपि रुग्णवाहने तेन सह गन्तुं शक्ये वा महोदय? न महोदय, आतुरालयस्य कर्मकारगणाः व्यवहरिष्यन्ति। युवां गृहे तिष्ठताम्। श्वः युवां मम चिकित्सालयम् आगमिष्यतः। युवाभ्यां कोविड परीक्षां करोमि। अस्तु, नमो नमः। नमो नमः महोदय, धन्यवादः। श्वः मिलामः। शीघ्रं तव पितुः वस्तूनि आसीनोतु। श्रीनारायणमहोदयः चिकित्सालये 3 मासेभ्यः करोनारोगात् अधिकम् अशटत्। तदनन्तरं यापयितवान्। रोगनिरोधनं स्वीकृत्य गृहम् अवलत्। एतत् घटनायां 18 वर्षान् पश्चात् नमो नमः महोदय। भवान् श्रीमान् नारायणजा मातां निरञ्जनमहोदयं खलु? आम्, परन्तु भवान् कः? कथम् आवयोः नाम्नि जानाति? अहं कृषाणु। भवतः मां न जानाति, परन्तु अहं भवतः ध्वनिना अवगच्छामि। अहमेकः अनाथः। शक्ति अनाथालयतः आगच्छामि। जनसेवां करोमि। किञ्चित् दक्षिणामीप्सति वा, अथवा कोऽपि विक्रयभाषणं वा? न महोदय, अहं भवता निजालापं चिकीर्षामि। अन्ते आगच्छामि वा? आगच्छतु। अहं भवतः कनिष्ठम्, अतः मया नाम्ना सम्बोधयतु। मां विश्वासं कर्तुं धन्यवादः महोदय। भवतः धर्मपत्नीं निर्मला महोदयं कथमस्ति? हो, कथम् अस्माकं सर्वान् नामानि जानासि? निरञ्जन, पश्यतु, अस्माकं चीनी मित्रौ लियोंग लिडिये आगच्छतः। स्वागतं लियोंग लिडिये। आगच्छताम्। सर्वं कुशलं वा? कुशलं भवावः महोदय। बहुकालाय भवन्तः न दृष्टवान् खलु, अतः मेलितुम् आगतवन्तौ। अधः नमालाम् अमिलताम्। आम् महोदय, दर्शनाभ्यासं करोनावेगस्य पश्चात् पूर्णतः परिणमितवान् खलु?
अस्तु, परन्तु भवान् कः? नमो नमः निर्मला महोदय, भवती कथमस्ति? सः भवन्तौ कुमारं वा? मम गतनमने तस्य प्रति न श्रुतवान्। भवतः नाम किम्? नवीन्, भवतः गतनमनं कदा अभवत्? तिष्ठतु, वदिष्यामि। परन्तु कदा मम नाम जानाति? सः प्रथमसमये अस्माकं गृहम् आगतवान्, परन्तु मम नाम च अस्माकं पितुः नाम अपि जानासि प्रिये। हो, त्वं कोऽपि अन्वेषकार्यालयात् आगच्छसि वा? तव उद्देशं किम्? चिन्ता मास्तु महोदय, सर्वं शृण्वन्तु। अहमेक साधारणव्यक्तिमस्मि, कमपि वञ्चयितुं न आगच्छामि। गत 18 वर्षान् मम मनसि एकभारम् आसम्। भवतां मिलित्वा विमोचनं लिप्से। भारं वा? मया न अवगतम्। प्रिये, भवतीं किञ्चित् अवगतं वा? महोदय, भवन्तं किञ्चित् अवगतं वा? अहमपि विकृतः अनुभवामि। वस्तुतः अहं व्यपदिशतुमिच्छामि। व्यपदिशं? भारं? सम्भ्रमं पर्याप्तं। शीघ्रं वद। अस्तु अस्तु, परन्तु प्रथमे शौचालयमुपयोगं करवाणि वा? प्रिये, वयं सतर्कं भवेम। सर्वं करदूरवाणीं हस्ते एव स्थापयन्तु। अस्तु निर्मला, एषः शङ्कशीलयुवकः भवति। सुरक्षार्थम् आरक्षकान् आह्वयतु वा? तिष्ठन्तु तिष्ठन्तु, प्रथमे त्वां पूर्णतः शृणुवामः। कोऽपि समस्या अस्ति वा? किमर्थं सर्वे सोचितः दृश्यन्ते? कोऽपि नास्ति, तव भाष्याय प्रतीक्षन्ते। अस्तु अस्तु, भवतोः पिता एकः मतपुरुषः आसीत्। सः सर्वदा किञ्चित् अजपत्, उचितं वा? अस्तु, भगवद्गीतायाः अथवा रामायणस्य श्लोकान् सदा जपितुं तस्य शीलम् अभवत्। परन्तु कथं त्वं जानासि? अहं तेन सह स्वल्पकालं वसितवान् आसम्। इदानीं श्लोकौ एव जपितवान् इति अहं स्मरामि। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज, अहं त्वा सर्वपापेभ्यो मोक्षयिष्यामि मा शुचः। अथवा सकृत्तेव प्रपन्नाय तव अस्मि इति च याचते, अभयं सर्वभूतेभ्यः ददामि एतत् व्रतं मम। उचितं वा? उचितम्। इदानीं तस्य प्रियश्लोकौ अभवत्। आवाम् अपि तौ श्लोकौ जानावः। इदानीं भगवद्गीता रामायणयोः शरणागति श्लोकौ स्तः। उत्तमम्। यद्यपि तस्मिन् समये तदर्थं न अचेतम्, अहं तस्य प्रस्तावान् अरोचे। ते मां शान्तिं दत्तवान्। हो, असत्यवचनान् न वदतु। आवयोः पिता सर्वदा आवाभ्यां सह वसितवान् आसीत्, परन्तु
कदापि त्वां न दृष्टवन्तौ। सः करुणकेरा चिकित्सालये भवत्याः पित्रा सः बभूव इति अहं मन्ये। अस्तु नाथ, लियोङ्ग् महोदय उचितं भवेत्, अतः एव आवां न अदृश्यावः। भवतः विचारान् श्लाघनीयाः। अहम् अन्वेषकार्यालयात् अथवा करोना केर् चिकित्सालयात् न आगच्छामि। अहं मम कुक्कार्याय व्यपदिशितुमेव आगच्छामि। परन्तु किमर्थं व्यपदिशतु? सः भवत्याः पितरं धनेन अशतत् इति अहं मन्ये। अधुना अपराधिनः अनुभूत्य व्यपदिशतुम् इच्छति। अनुमानं न कुर्वामः, त्वां वदतुम् अनुमन्यसे। धन्यवादः महोदय। वैद्यः भवन्तौ पितरमेकम् औषधं करोना समये दत्तवान्, परन्तु तत् औषधं निष्फलम् अभवत्, स्मरति वा? वैद्यः अपि तत् औषधं निष्फलमिति उक्तवान् आसीत्। निरञ्जन, अधुना अहम् ऊहामि। एकः भेषजकारः पूर्वदिने तद् औषधम् आनीतवान् आसीत् खलु? सः एव तद् भेषजकारम्। त्वम् अशुद्धम् औषधं समर्पितवान् खलु? न महोदय, तत्समये मम जननमपि न अभवम्। तदा किमर्थं व्यपदिशतु? अहम् एतस्मै कर्मान्तराय जहामि। वस्तुतः अहं मम बन्धुना सह एव तत् औषधं निष्फलं कृतवान् आसम्। तव जननम् अपि न अभवत् चेत् कदा औषधनिष्फलं कर्तुम् अशक्यता अतिविलक्षणम्। नमो नमः। भवन्तः नाटकस्य आनन्दं लभन्ते इति मन्ये। कृशानुकः 8 वर्षेभ्यः अनन्तरं किमर्थं व्यपदिशितुम् इच्छति? एते भवन्तः अनुमानं कर्तुं शक्नुवन्ति वा? भवतः अनुमानस्य सत्यापनार्थम् अग्रे पश्यन्तु। महोदय, मम भाष्यं सत्यमेव। औषधनिष्फलं त्वं, तव बान्धवः, त्वं किं वदति? अहं नावगतम्। भवन्तः किञ्चित् चेतन्ति वा? स्पष्टेन व्याख्यायतु, न चेत् आरक्षकान् आह्वयिष्यामि। एतत् सर्वान् किञ्चित् वीक्षान् भवेयुः। अहमेक करोना विषाणुना भवतोः पितुः शरीरे अभवम्। अहं पूर्वजन्मे करोना विषाणुम् आसम्। भवतोः पितुः अनेकान् कष्टान् दत्तवान्। करोना विषाणुनेव औषधं निष्फलं कृतवन्तः। मम कार्याय अधुना अपराधिनः अनुभवामि, अतः व्यपदिशतुम् आगच्छामि। वा, अति उत्तमकथां च विकल्पनम्। तातः इदानीमेकं चलच्चित्राय कल्पयितुं शक्यते। अतिरूढिं भवेत्। भवन्तः विश्वासं न कुर्युः इति अहं चेतयामि, परन्तु एतैव सत्यम्। तूष्णीं भव। अन्ये एकं कर्मान्तरं वा? एतैव यथार्थसिद्धो। वयमेकः विषाणुसङ्गम् आस्म। अस्माकं सङ्गं पूर्वं 5 मनुष्येषु अन्ते आस्म।
भवतोः पिता आकुलविपणौ चायं पातुं समये तस्य शरीरे वयं प्रवेशितवन्तः। तत्पश्चात् करोना परीक्षायां भवतोः पितरं करोना पुष्टीकरणम् अभवत्। एतत् प्रत्यायकं भवति वा? प्रिये, अस्माकं पितुः आपणगमनं सत्यं वा? आम् निरञ्जन, अस्माकं पिता एकसप्ताहं पूर्वम् आपणं चायं पातुं गतवान् आसीत्। तत्पश्चादेव अस्वस्थः अभवत्। तथैव इदानीं यद्यपि न विश्वासाहं शेषमपि न कर्तुं शक्नोमि। परिणमनं न कुर्वाम, अग्रे वद। साधारणतः विषाणोः भावं नास्ति, परन्तु बहिर्लोकायं प्रतिवदितुं शक्यते। तव पितुः शरीरे प्रवेशितुं समये अहमेकः सामान्यविषाणुम् आसम्, परन्तु शनैः स्वल्पमस्माकं भवतोः पितुः प्रस्तवान् अलोभयाम, परन्तु न्यूनम् अभवन्। अन्यविषाणवः भवतोः पितुः शरीरे औषधधाराम् अनियच्छन्, अतः एव औषधम् अवीर्यः अभवत्। अन्वयं वलते। अस्तु भगिनी, भवती उचितं वदति। औषधवीर्यस्य कारणं स्पष्टं भवति। एकस्थ अहमपि प्रस्तवान् अरोचे उत्तेजनप्रभावाय हिंसाकार्यान् ऊनीकृतवान्। भवतोः पितुः रोगनिरोधनेन मम पूर्वजन्मं समाप्तम् अभवत्। पूर्वजन्मस्य निपुणकर्माभिः अधुना मनुष्यः भवामि। मम नाम अपि विषाणोः कृषाणु सञ्जातः। कथां सम्यक् भवति। मम विद्यालयस्य प्रतियोगितायां भुक्तुं शक्नोमि। नवीन, तूष्णीं भवतु। तव भाषणे किञ्चित् अन्वयं पश्यामि। भवतः सिद्ध्ये धन्यवादः महोदय। क्षम्यतां, विलम्बितः अभवत्। अहम् अनाथाश्रमम् एकं सन्देशं त्यजित्वा प्रत्यागच्छामि। यद्यपि तस्य भाषणे किञ्चित् याथार्थ्यं भवति, तथापि रूपणम् एव। अस्तु, तस्य पुनर्जन्मविषयम् एव किञ्चित् द्वन्द्वी भवति। अग्रे शृणवामः। नमो नमः लता नटराजौ महोदयौ, भवन्तौ स्वागतम्। नमो नमः सर्वेभ्यः। सर्वं कुशलं वा? किमर्थं सर्वं शोचितः दृश्यन्ते? अनुचितसमये आगतवतौ वा? न भगिनी, एकः मनुष्य तस्य पूर्वजन्मदोषाय व्यपदिशति। आकर्षकविषयं खलु? वयं तस्मिन् चर्चायां स्मः। भवन्तौ अपि शृण्वावः। पूर्वजन्मदोषाय वा? पूर्वं कदाचित् न श्रुतवती। किं जातम्? अहं कथयिष्यामि। विलक्षणं खलु? चलचित्रं सादृशं दृश्यते महोदय। नवीनमपि तदेव कथयति। वयमपि तथैव अनुभवामः। पुनः सर्वेभ्यः क्षम्यताम्।
यद्यपि कस्मिन् क्षणाय भवतः समाचारं सत्यम् इति भजामः, तथापि कदा तव पूर्वजन्मस्य विषयं तनामः। उत्तमं भगिनी, अहम् अपि तदेव चिन्तितवान्। उत्तमप्रश्नः। शैशवात् 3 नामानि मम मनसि सर्वदा गच्छन्। मनसि कानि दृश्याणि अपि अपश्यम्, परन्तु तत् अर्थं न अवगतम्। निपुणवैद्यमपि संवदितवान्। सः सर्वान् परीक्षान् कृतवान्। तदनन्तरं मयि किञ्चित् विशेषशक्तिं भवितुं सः अरेकत। अनन्तरं अहम् आश्रमे भगवद्गीतां पठितुम् आरम्भं कृतवान्। मम गुरुः वेदानां च भगवद्गीतायाः पण्डितः अस्ति। तत्पश्चात् अहं मम मनविचारान् तेन सह भजितवान्। सः मां 3 नामानि पृच्छवान्। तानि नारायणमहोदयस्य च भवतोः आसन्। तानि उच्चितानि अभवन्। तत्पश्चात् मम गुरुः अनेकानि प्रश्नानि पृच्छवान्। तस्य वेदानां च भगवद्गीतायाः विज्ञानेन एतत् मम पूर्वजन्मस्य स्मरणम् इति सः अविवृणुत। सः भगवद्गीतायाः उपस्थार्थमपि पाठयितवान्। शनैः अहं मम पूर्वजन्मस्य गत 3 मासस्य सर्वान् वृत्तान्तान् अपरीक्षे। एतत् भवतोः पितुः शरीरे मम विषाणुना प्रवेशमपि अगृह्णम्। सर्वान् उच्चितान् अभवन्। भवन्तः मम गुरुणा अपि सत्यापयितुं शक्यते। इदानीं प्रत्यायकं वा? भवतः आलापे गम्भीरम् अनुभवामि, परन्तु किमर्थं पूर्वजन्मस्य कार्याय अधुना व्यपदिशतुम् इच्छसि? अहं भवतोः पितुः जपन्तौ श्लोकौ अपि शिक्षे। यदा लियोङ्ग् महोदय उक्तवान् तौ शरणागतिश्लोकौ एव। तौ महाभारतरामायणयोः कृष्णरामाभ्याम् उक्तवतौ। भवतोः पितुः इदानीम् एकभावेन जपितवान् आसीत्। तस्य जपस्य निष्कपटश्रवणमात्रेण अहं विषाणोः अधुना कृषाणुं परिणमितवान्। श्लोकशक्तयोः अनुमानं कर्तुं शक्यन्ते। भवतोः पितुः एकः महान् पुरुषः अभवत्। तं विषाणुना अहम् अकामकृत अनेकानि कष्टानि दत्तवान्। अधुना दोषिणः अनुभवामि। निपुणकर्माणां सञ्चयनम् एव मम एतत् जन्मस्य लक्ष्यं भवेयम् इति मम गुरोः बोधनमपि। अतः एव व्यपदिशतुम् इच्छामि। एते शरणागतिश्लोकौ श्रुतवान्, परन्तु एतयोः महाबलौ न ज्ञातवान्। भवतोः पिता अवश्यं श्लोकयोः प्रस्तावेन एदयितवान् इति अहं मन्ये। अस्तु महोदय, भवतः वचनं सत्यम् एव। अद्य किञ्चित् नूतनं ज्ञातवन्तः। उत्तमम्। शरणागतिश्लोकाभ्यां भवन्तौ विचारौ सत्यमेव। अद्य प्रभृतिः प्रतिदिनम् एते जपं करिष्यामि। नवीन्, प्रतिदिनं प्रातःसन्ध्यायां त्वमपि जपं कुर्याः। अस्तु माता, अन्ते मयि कोऽपि विकल्पं नास्ति। तव स्पष्टीकरणं सम्यक् एव, परन्तु
अस्माकं ज्ञानम् एतत् विषये न्यूनं भवति, अतः इदानीं शोधनमपि अयाचत। परन्तु कथं? चिन्ता मास्तु महोदय, किञ्चित् समयं प्रतीक्षां कुर्वतु। मम गुरुः अत्र आगत्य भवतां शङ्काः पुनातुम् अप्रार्थये। सः कदापि आगमिष्यति। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः, गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। श्री गुरुभ्यो नमः। स्वागतं गुरवे। भवतोः पितुः पूर्वजन्मे मम गुरुम् अभवत्। एषः एतस्मिन् जन्मे मम गुरुः श्रीमान् बालकृष्णशास्त्री अस्ति। अहं भगवद्गीतां च उपनिषदं भवतः गत 10 वर्षाय पठामि। नमो नमः महोदय, स्वागतम्। अस्माकं गृहे स्वागतम्। किञ्चित् पातुमानेयं वा? सर्वेभ्यो नमो नमः। श्रीकृष्णः भवतः एधयेत्। न भगिनी, अद्य मम आहारं पूर्तिम् अभवत्। धन्यवादः। भवन्तं प्रति अधिकं श्रुतवती। मम सख्यः अपि भवतः भगवद्गीतां पठन्ति। भवन्तं मेलितुम् अतिप्रसन्नम् अनुभवामि। भवतः भगवद्गीता कक्षायाम् अहम् अग्रिमवारं मेलयामि। स्वागतं महोदय। एषाः मम पार्श्वबन्धवः सन्ति। कृशानोः आलापे विश्वासं कर्तुं किञ्चित् कठिनमेव, परन्तु तव एकभावं दृष्ट्वा अविश्वासमपि न कर्तुं शक्ये। पितरं प्रतिदिनं एते श्लोकौ जपितुं श्रुतवान्, परन्तु ध्यानं न दत्तवान्। किमर्थं कृशानो पूर्वजन्मस्य कुकार्याय व्यपदिशतुम् इच्छति इति स्पष्टं न भवेम। प्रसन्नम् अनुभवामि। सर्वे भगवद्गीता कक्षायां मेलयितुं शक्यन्ते। कृशाणुः मां सर्वं व्याख्यायितवान्। 2 मुख्यसन्देशौ कृशाणोः कार्यं पुनाताम्। प्रथमे भगवद्गीतायाः 9म अध्यायस्य 30 श्लोकः वदताम्। अपि चेत् सुदुराचारः भजते मामनन्यभाग् साधुरेव समन्तव्यः सम्यग् व्यवसितो हि सः। अर्थात् अपराधीन् अपि साधुना परिणितुं शक्यते यदा सः योजनेन देवं सम्पूजयेत्। परिणामेन विषाणोः कृशाणुं परिणमितः। अग्रे प्रत्येकजीवराशिं पूर्वजन्मेभ्यः पापानामेकं सरसीं समाचिनोतः। एतेषाम् अंशेभ्यः एव जीवराशिः वर्तमानजन्मं लातवान्। वर्तमानजन्मस्य अन्ते तस्य वासप्रकारात् किञ्चित् पापान् सरसीं प्रत्यागमिष्यन्ति। पापानां गणनं कोऽपि न ज्ञातः।
पुनः समक्रमे नूतनजन्मं निपतति। यावत् सरसीमृक्तजातः जीवनमरणचक्रम् अनुवदति। भगवान् श्रीकृष्णः एतस्मै सिद्धिं भगवद्गीतायाः 18 अध्यायस्य एतत् श्लोके प्रेषयति। श्लोकं वदताम्। सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि मा शुचः। श्लोकस्य तात्पर्यं पश्यामः। यः देवशरणागतिं निष्ठया अनुसरति भगवान् श्रीकृष्णः तां तस्य पापानां प्रक्रियेभ्यः रक्षयिष्यति। अर्थात् सः जन्ममरणचक्रात् विनिर्मुक्तः। शरणागतिमार्गम् एव श्रेष्ठः इति श्रीवेदान्तदेशिकः अपि पादुकासहस्रं ग्रन्थे विश्वासेन कथयितवान्। अनेकान् महानुभावान् अपि तदेव अतीते अनुसरितवन्तः। भवतोः पिता अपि तदेव अनुसरितवान्। पूर्वजन्मे शरणागति श्लोकयोः अर्थं ज्ञातं विना श्रवणमात्रेण कृशाणु आशिषं प्राप्तवान्। परन्तु एतस्मिन् जन्मे अर्थं ज्ञात्वा अनुसरति। इदानीं कृशाणोः किमर्थं व्यपदिशितुमिच्छति अथवा तस्य लक्ष्यं किम् इति अवगतं वा? अतिस्पष्टीकरणं भवति। धन्यवादः महोदय। भवतः भगवद्गीताकक्ष्यायाम् अहमपि मेलयिष्यामि। एतत् स्पष्टीकरणेन तव व्यपदेशम् अस्वीकृतं न शक्ये। सुज्ञविवरणाय अपि धन्यवादः। अहमपि तथैव चिन्तयामि। धन्यवादः। धन्यवादः सर्वेभ्यः। शमितः अनुभवामि। भगवद्गीतायाः महत्त्वं दर्शयितुं धन्यवादः महोदय। सर्वेण एतत् ग्रन्थं पठनीयः। अनुसरणीयः अपि। उचितं लियांग लिडिये। अस्तु। यद्यपि भगवद्गीतां पूर्वयुगे कथयतः एतत् पाठनान् कलियुगे अपि सिद्ध्ययामः। महान्तं महोदय। अद्य वयं कृशाणोः च भवतः एकं महान् पाठं ज्ञातवन्तः। अतिप्रसन्नम् अनुभवामि। प्रत्यागते श्वः 100 मुद्रां तव अनाथाश्रमं वितरणं करिष्यामि। उत्तमं निरञ्जनः। एतेन आवामपि निपुणकर्माः सञ्चिनोतुं प्रारम्भं कुर्वताम्। उचितः वदितवती भगिनी। भवत्याः पिता अर्थात् मम गुरुः सर्वदा महान् साधुं भविष्यति। पुनः धन्यवादः। क्षमाय क्षम्यतां गुरवे। कृपया मम नमस्कारं स्वीकुर्वतु। कृष्णस्य अनुग्रहेण सर्वेभ्यः सुखिनः भवन्तु। लियोंग लिडिये शान्तिमन्त्रं वदतां वा? ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति
शान्ति शान्ति शान्तिः।